శ్రీగురుభ్యోనమ శరన్నవరాత్రులలో రెండవ రోజు బ్రహ్మచారిణీ దేవి అలంకారం ఈ బ్రహ్మచారిణీ దేవి ఎవరంటే పార్వతీదేవి శివుణ్ణి వివాహమాడ్డం కోసం తీవ్రమైన సాధన తపస్సు చేశారు అప్పుడే పార్వతీదేవికి బ్రహ్మచారిణి అనే పేరు వచ్చింది బ్రహ్మచారిణీ దేవి అమ్మవారి అష్టోత్తర శతనామావళి మరియు ధ్యాన శ్లోకం తెలుసుకుందాం ब्रह्मचारिणे अष्टोत्तरशतनामावली ॐ अपर्णायै नमः ॐ ब्राह्म्यै नमः ॐ आर्यायै नमः ॐ दुर्गायै नमः ॐ गिरिजाय नमः ॐ आद्यायै नमः ॐ दाक्षायण्यै नमः ॐ त्रिनेत्रायै नमः ॐ चण्डिकायै नमः ॐ महातपायै नमः ॐ अम्बिकायै नमः ॐ सुन्दर्यै नमः ॐ सर्वाण्यै नमः ॐ निर्मलायै नमः ॐ रुद्रा्यै नमः ॐ महादेव्यै नमः ॐ शिवायै नमः ॐ भक्तरक्षायै नमः ॐ भवान्यै नमः ॐ कुमार्यै नमः ॐ ईश्वर्यै नमः ॐ कन्यायै नमः ॐ वुमायै नमः ॐ युवत्यै नमः ॐ गौर्यै नमः ॐ प्रौढायै नमः ॐ काळ्यै नमः ॐ अमेयायै नमः ॐ हेमवत्यै नमः ॐ विक्रमायै नमः ॐ कम्बुकण्ठ्यय नमः ॐ सर्ववेद्यायै नमः ॐ कान्तायै नमः ॐ श्यामाङ्गायै नमः ॐ कदम्बवनसंस्थिताय नमः ॐ कालज्ञायै नमः ॐ महासौन्दर्याय नमः ॐ शकरप्रियाय नमः ॐ महामुक्तिप्रदायै नमः ॐ सर्ववाहनवाहनायै नमः ॐ अलक्ष्मीविनासिन्यै नमः ॐ सर्वशास्त्रमयै नमः ॐ भक्तानां मङ्गलप्रदायै नमः ॐ सर्वासुरविनाशायै नमः ॐ परमात्मप्रियायै नमः ॐ सर्वास्त्रधारिण्यै नमः ॐ परमशिवप्रियायै नमः ॐ शङ्करप्रियायै नमः ॐ विष्णुशक्तयै नमः ॐ सुगन्धधूपसम्प्रीतायै नमः ॐ शिवशक्तयै नमः ॐ सौगन्धिकलसत्कचायै नमः ॐ ब्रह्मशक्तये नमः ॐ सत्यायै नमः ॐ आदिशक्त्यै नमः ॐ सत्यानन्दस्वरूपिण्यै नमः ॐ महाशक्त्यै नमः ॐ शम्भुपत्न्यै नमः ॐ सर्वलोकवशङ्कर्यै नमः ॐ सदायै नमः ॐ सर्वराजवशङ्कर्यै नमः ॐ सर्वविदायै नमः ॐ सर्वाभीष्टप्रदायै नमः ॐ सूक्ष्माङ्ग्यै नमः ॐ सर्वविद्याप्रदायै नमः ॐ सर्वागमस्वरूपायै नमः ॐ सदाशिवमनःप्रियायै नमः ॐ शरणागतरक्षण्यै नमः ॐ नित्ययौवनायै नमः ॐ शीघ्रसिद्धिदायै नमः ॐ लावण्यनिधयै नमः ॐ साधुसेव्यायै नमः ॐ भक्तरक्षायै नमः ॐ साधुगमायै नमः ॐ कामकोटिपीठस्थायै नमः ॐ साध्वै नमः ॐ वाञ्छितार्थयै नमः ॐ सागरायै नमः ॐ चन्द्रवदनायै नमः ॐ शारदाय नमः ॐ गुणप्रियायै नमः ॐ शीघ्रगामिन्यै नमः ॐ पुण्यस्वरूपिण्यै नमः ॐ बालायै नमः ॐ दयाधारायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ दयारूपायै नमः ॐ सर्वपालिन्यै नमः ॐ कलशहस्तायै नमः ॐ मेधायै नमः ॐ विष्णुसहोदर्यै नमः ॐ मधुदैत्यविनाशिन्यै नमः ॐ अनन्तायै नमः ॐ ज्ञानस्वरूपिण्यै नमः ॐ आराध्यायै नमः शम्भुवनितायै नमः ॐ योगायै नमः ॐ शतक्रतुवरप्रदायै नमः ॐ हरप्रियायै नमः ॐ विमलायै नमः ॐ क्रियायै नमः ॐ ज्ञानायै नमः ॐ भक्तिमनोह्लादिन्यै नमः ॐ आनन्दपूरितायै नमः ॐ मङ्गलायै नमः ॐ मञ्जुलायै नमः ॐ महामङ्गलनायिकायै नमः ॐ ब्रह्मचारिण्यै नमः अम्मवारि ध्यानश्लोकम् दधानाकरपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा

देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमाला कमण्डल देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधाना करपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमाला कमण्डल देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा

देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा

देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधाना दधानाकरपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधाना दधामाभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधाना दधानाकरपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दरपद्माभ्याम् अक्षमाला कमण्डलु ब्रह्मचारिण्यनुत्तमा देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमाला कमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा दधानाकरपद्माभ्याम् अक्षमालाकमण्डल देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा